अथ आत्मरक्षा कर्तव्या मनो ज्योतिर्जुषतामाज्यं विच्छिन्नं यज्ञगुंसमिमं दधातु बृहस्पतिस्तनुतामिमन्नो विश्वे देवा इहमादयन्ताम् गुह्याय नमः अभोऽद्यग्निः समिधा जनानां प्रतिधेनुमिवायति मुषासम् यक्वा इव प्रभया मुज्जिहानाः प्रभानव सिस्रतेनाकमच्छा नाभ्यै नमः अग्निर्मूर्धा दिवः ककुत्पतिः पृथिव्या अयम् अपागुं रेतागुंसि जिन्वति हृदयाय नमः मूर्धानं दिवो अरतिं पृथिव्या वैश्वानर मृताय चातमग्निम् कविगुं सम्राजमतिधिञ्जनाना मासन्नापात्रं जनयन्त देवाः कण्ठाय नमः मर्माणि ते वर्मभिश्चादयामि सोम स्वाराजामृते नाभिवस्ताम् उरोर्वरीयो वरिवस्ते अस्तु जयन्तं त्वामनुमदन्तु देवाः मुखाय नमः जातवेदाय दिवा पावकोऽसि वैश्वानरो यदि वा वैद्युतोऽसि शं प्रजाभ्यो यजमानाय लोकम् ऊर्जं पुष्टिं दददभ्याववृत्स्वा शिरसे नमः।